హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మా ఊరు గుడిలో ఆంజనేయ స్వామి జరిగిన అభిషేకాలండి. ప్లీజ్ లైక్ చేయండి. ఎవరు లైక్ చేయట్లేదు. లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. నాకు చాలా హెల్ప్ అవుతుంది. तस्य बाधेदेनः उषधीरिव मातरः तस्मादरङ्गमाङ्गोऽस्यक्षजाय जन्मद आपोजनयदाजनः ॐ दत्तं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञवदे दैवीः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेशं शं नोऽस्तु द्विपदेः शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः भूमिं विश्वतो वृत्तात्यधिष्ठद्दशाङ्गुलम् पुरुषे वेदगुं सर्वं यद्भूतं यच्च भव्यम् उदान्ततत्त्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमादोच्छाय विश्वपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्थवदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वज्ञः रामतो आशनादशने अभि तस्मात् विराटजायता विराजो अधिपुरुषः सचादोऽत्यरिष्यता पश्चात् भूमिमदोवरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसुन्दोऽस्यासीदाज्यं ग्रीष्मैत्मशरद्दभिः सप्तास्यासन् परिदयः त्रिसप्तः समितकृतः देवा यद्यज्ञं दर्वाणान्नवत्नन् पुरुषं वशुं तयज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमकृतः तेन देवा अजयन्ता साध्यारुषेश्च तस्मादिज्ञात् सर्वहदः रुजस्साम्राजं च विराजं च ओम अद्भ्यः संबोध पृथिव् तमेवं विद्वानमृतः भवति नान्यत्तं दाहिनाय विद्यते यज्ञेन यज्ञमजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्य जन्ते यत्र पूर्वेदाद्यासं दिवसाः ओम अद्भ्यः संबोध पृथिवेरसाच्चा विश्वकर्मणस्तमवर्तादि नरजतश्चां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वमृजानम् अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनीं श्रियं देवीं वाग्वये श्रीर्मार्देवीर्गां जोहोस्मितां हिरण्यप्राकारामार्धां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां योपक्वये श्रियं चन्द्रां प्रवासां यशसा ज्वलन्तीं श्रियं लोकेस्तव वृक्षोदबिल्वः तस्य वराणि दिवसानुदान्तो मायान्तरायाश्च बाह्य लक्ष्मीः उपैदुमां देवतामा गोतिं वाचः सत्यमशीमही वशुं नाम रूपमन्नस्यामयि श्रीं रेतां यशः कर्तमेन प्रजाभूता मयि सम्भवकर्तमाश्रियं वासय मे गृहे महातरं पद्मवारिणीम् आपश्वजन्तु सिक्तानि जिक्तेदवस मे गृहे निज देवीं मातर्गुं श्रीं वासय मे गृहे आर्द्राम्यः करिणीं यष्टिं पिङ्गलां पद्मवारिणीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्राम्यः करिणीं यष्टिं पिङ्गलां पद्मवारिणीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीं नवगामिनीं यस्यां हिरण्यं प्रपोतं गावोदास्वोऽस्वान् विन्देयं वृजानहं शंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु वेशं शं नोऽस्तद्विपदे शं चतुष्पदे ॐ शान्तिः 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 स भूमिं विश्वतो वृत्त्वात्यतिष्ठद्दशाङ्गुलम् पुरुषे वेदगुं सर्वं यद्भूतं यच्च भव्यं ताम्रतत्त्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमादोऽध्यायागुश्चपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्धौदैत्पुरुषः पादोऽस्येह भवात् पुनः ततोदमिदकृतः देवाय दिग्जं धर्वाणां वर्णां हरिणीं सुवर्णरजतश्चां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीं नवगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं वृजानहम् अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनीं श्रीं देवीमुपाह्वये श्रीर्मादेवीर्जषदां तां जोहोस्मितां हिरण्यप्राकारामार्धां जलशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्त्वात्यतिष्ठद्दशाङ्गुलम् पुरुषे वेदगुं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमादोऽध्यायागुश्चपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादयज्ञवतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्मैद्मशरद्दभिः सप्तास्यासन् परिदयः त्रिसप्तः समितकृतः देवा यद्यज्ञं धन्वानाम् अवध्नन् पुरुषं वशुं
तय्यज्ञन् बर्हिषि प्रोक्षन् वरुषं जातमग्रतः तेन देवा अजयन्ता साध्यारुषेश्चये तस्माद्यज्ञात् सर्वहदः अमृतं वृषदाज्यं वशोगुस्ताभिश्चक्रे सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वमृजानहम् अश्वपूर्वां रथमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपाख्वये श्रीर्मार्देवीर्जुषदां कांसोऽस्मितां हिरण्यप्राकारामार्धां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां वर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोदविल्वः तस्य वराणि तपसानुदां तुमायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमां देवसखा कीर्तिश्चमेना सह वरादुर्बोधोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुक्तिं ददातु मे क्षुप्तिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्गतमे गृहत् श्रीगन्धान् धारयामि कस्तूरे कुङ्कुमविलेपनं समर्पयामि सुगन्धद्रव्याणि समर्पयामि सर्वाभरणानि समर्पयामि पुष्पै पूजयामि पुष्पालेस्तुंड ఒకటిగా ఓం మారుదయ నమః పాదో పూజయామి ఓం సుగ్రీవసకాయ నమః గురుపో పూజయామి ఓం మంగళమిత్రాయ నమః జంగే పూజయామి ఓం రామదాసాయ నమః ఊరు పూజయామి ఓం అక్షఘ్నాయ నమః గడిం పూజయామి ఓం లంకాదహనాయ నమః వారం పూజయామి ఓం సంజీవర్ణగాత్రే నమః స్కందో పూజయామి ఓం సౌమిత్రి ప్రాణదాత్రే నమః అక్షఫలం పూజయామి ఓం కుంఠిదశకంఠాయ నమః కంఠం పూజయామి ఓం రామాభిషేకకారిణి నమః స్తో పూజయామి ఓం మంత్రరచిత रामनाय नमः वक्त्रं पूजयामि ओम प्रसन्नवदनाय नमः वदनं पूजयामि ओम पिङ्गलनेत्राय नमः नेत्रौ पूजयामि ओम श्रुतिपरायणाय नमः श्रोत्रे पूजयामि।